ॐ वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। व्याकरणस्य पूर्वस्मिन् पाठे आणुदित् सवर्णस्य चा प्रत्ययः इति सूत्रम् आलोचितम्। तत्र सारांशः एवं यदि क्वचित् अविधीयमानः अण् अस्ति अथवा उदित् अस्ति तर्हि सः अण् एवञ्च उदित् स्वस्य स्वसवर्णानां च संज्ञा भवति इति। तत्र किं जातम् इति चेत् का समस्या उत्पन्ना अनेन सूत्रेण क्वचित् समस्या उत्पद्यते। यथा क्वचित् अयं यः अण् अस्ति सः अधुना सर्वदैव अविधीयमानः एव ग्राह्यः भवति। अविधीयमानः अण् अस्ति तर्हि एवञ्च अत्रत्यः अण् पूर्वेण नकारेण परेण नकारेण गृह्यते। पूर्वेणैवेन ग्रहास परेणैवेन ग्रहाः सर्वे पूर्वेणैवान् ग्रहामता ऋतेणुदित् सवर्णस्य इत्येदेकं परेण तु इति उक्तमस्ति। तर्हि एकः अवर्णः तस्य ये 18 भेदाः सन्ति तेषां संज्ञा भवति। परन्तु क्वचित् एवमपि आवश्यकं भवति यत् केवलं ह्रस्वः एव अकारः। ह्रस्वस्य कति भेदाः चेत् ह्रस्वः ह्रस्वस्य अनुदात्तः उदात्तः स्वरितः अनुनासिकः अनन् एवं रूपेण षड् भेदाः आवश्यकाः भवन्ति। अनुदात्तस्य प्रकटनम् एवं कर्तुं शक्यते। एवम् अनुदात्तः प्रदर्शयितुं शक्यते। उदात्तस्य प्रकटनार्थ स्वरितस्य प्रकटनार्थम् अत्र चिह्नम् अहं दातुं न शक्नोमि, तस्मात् तत् चिह्नम् उपरि अस्ति इति मन्यताम्। तर्हि अत्र अनुदात्तः अनुनासिकः अननुनासिकश्चेति द्वौ स्तः। तद्वद् अत्र अयम् उदात्तः अनुनासिकः अननुनासिकः इति द्वौ स्तः। स्वरितः चिह्नम् अस्ति इति मत्वा एवं षड् ह्रस्वाः सन्ति इति वयं जानीमः। इदं पूर्वमपि पठितमस्ति। क्वचित् ह्रस्वः अकारः अस्ति चेत् कार्यं भवतु इति वक्तव्यमस्ति। तस्य स्थाने भवतु, तस्मात् परं भवतु, तस्मात् पूर्वं भवतु इति किमपि वक्तव्यं भवति। तर्हि अत्र अस्य ह्रस्वस्यैव प्रकटनं कर्तव्यं चेत् कथं कर्तव्यं? यतोहि अनुदित् सवर्णस्य चा प्रत्ययः इति इदं यत् ग्रहणकशास्त्रं वर्तते तेन किम् आयातमिति चेत् एकः अण् स्वसवर्णानां स्वस्य च संज्ञा भवति। तेन अ इति अष्टादशानाम् इ इति अष्टादशानाम् इति एवं संज्ञाः एते भवन्ति इति अस्माभिः आलोचितम्। तस्मात् एकं सूत्रम् अत्र आनीतम्। तत्कालस्य इति सूत्रम् आनीतम्। तपरस्तत्कालस्य। किमिदं तपरस्तत्कालस्य? प्रथमं पदच्छेदः तपरः तत्कालस्य इत्येवं पदच्छेदः। तत्र सूत्रव्याख्यायां तपरः इति द्विः आवर्तनीयं भवति इति व्याख्याकारः वदन्ति। तपरः तपरः तत्कालस्य इति। तत्र तपरः तपरः तत्कालस्य इति। अत्र तपरः इति द्विः आवर्तनं। द्विः इत्यस्य अर्थः भवति वारद्वयं। द्विः इति वारद्वयं। त्रिः इत्यस्य अर्थः भवति वारत्रयम्।
अव्ययमस्ति। द्विः इति अव्ययम्। वार द्विः आवर्तनं कृतं, वारद्वयम् आवर्तनं कृतं भवति। तपरः इति द्विविधः समासः ग्राह्यः भवति। एकः समासः तात् परः तपरः। त इति यथा राम इति पदमस्ति, तस्य पञ्चमी का इति चेत् रामा। केवलम् अ इत्येव वर्णः अस्ति चेत् तस्य पञ्चमी का भवेत्? आ। केवलं त इत्येव एकः एकः शब्दः त अ इति, तर्हि अस्य पञ्चमी का ता इति एवं भवेत्। एवं रूपेण तात इति अत्र यत् तात अस्ति इति अत्र बोद्धव्यं। तात तात परः तपरः अर्थात् क्वचित् त वर्णः अस्ति, ततः परम् अकारः आगतः चेत् अयम् अवर्णः, अयम् अवर्णः त वर्णात् परम् आगतः, तर्हि यथा अत्र अहं लिखामि त इति लिखितमस्ति। इदं यद् लिखितम् अधुना त इति, अत्र किमस्ति? वस्तुतः त वर्णः, ततः परम् अवर्णः वर्तते। तर्हि अत्र अ, अयं यः अवर्णः वर्तते सः तवर्णात् परः अस्ति। तर्हि अत्र तात् परः तपरः। कः तपरः? अकारः। तपरः अकारः अस्ति। तकारात् परं विद्यमानः अकारः तपरः अकारः। तकारात् परं विद्यमानः अकारः तपरः अकारः अस्ति इति। एवम् अत्र द्वितीयः अर्थः तः परः यस्मात् सः तपरः, अर्थात तथा स्थितिः यत्र तकारः परं विद्यते। यदि अहम् अत्र एवं स्वीकरोमि, अत् इति अयं समुदायः कृतः। अत् अत्र क्षणम्, अत्र यः अ वर्तते अयं कीदृशः अस्ति? अकारात् परः तकारः अस्ति इति ईदृशः अयम् अकारः। ईदृशः अयम् अकारः तस्मात् परं तकारः अस्ति, तर्हि अयमपि तपरः। तस्मात् अयमपि तपरः अस्ति। तपरः अकारात् परः तकारः, तर्हि अयं तपरः अस्ति। उभयत्र इदं वा स्थलं भवतु, द्विविधं त इति वा स्थलं भवतु अथवा अत् इति वा स्थलं भवतु, उभयत्र तपरः एव अस्ति। परन्तु त इत्यत्र तात् परः अकारः, अत्र तु अ, तकारः परः यस्मात् तादृशः अकारः। एवञ्च उभयत्र अकारः एव मुख्यः वर्तते। त योजनम् अत्र किञ्चित् कार्यार्थम् आनीतम्। अधुना तपरः इति शब्दस्य समासद्वयम् अस्माभिः दृष्टम्। कः अर्थः? तदर्थम् उक्तं तत्कालस्य इति। किम् इदं तत्कालस्य? तर्हि अयमपि बहुव्रीहि समासः वर्तते। बहुव्रीहि समासः। किम् इदं? अ, तत्कालस्य इति तस्य कालस्य इव, तस्य उच्चारणस्य कालः इति एवं। मध्ये तु उच्चारणस्य आवश्यकं भवति। उच्चारणस्य कालः इव, कुत्रापि उच्चारणस्य कालः इति सौकर्यार्थं सुबोधं भवतु तदर्थम् इदम्। तस्य उच्चारणस्य कालः इव उच्चारणस्य कालः यस्य सः तस्य इति। षष्ठी तत्कालस्य इत्यत्र षष्ठी वर्तते, तस्मात्
यदि उच्चारणस्य इति पदं नास्ति तर्हि एवमत्र मूले किमस्ति तत् कालस्य। कालस्य इत्यत्र कालः इव, कालः, यस्य, तस्य, यतोहि षष्ठी वर्तते अन्ते इति एवं तत्कालस्य, कालः एव तत् एवञ्च तस्य इति प्रथमं तदस्ति तर्हि तस्य इति क्रियते। एवं रूपेण किमिदं वक्तुमिष्टम्, एवम् अत्र बोद्धव्यम्। यदि अत् इति लिखितम् अस्ति तर्हि अत्र तपरः अस्ति। तपरः कः? तपरः अकारः अस्ति। अधुना तवर्णयोजनात् पूर्वं विद्यमानः अयम् अकारः, तस्य उच्चारणकालः कियान्? एकमात्रिकः, अर्थात् ह्रस्वः। एकमात्रिकः उच्चारणकालः। तस्य उच्चारणकालस्य, तस्य उच्चारणकालः यावान् वर्तते तावान् उच्चारणकालः यस्य, अकारस्य उच्चारणकालः एकमात्रिकः, तस्य उच्चारणकालः यस्य वर्तते तस्य अयं संज्ञा भवति। परन्तु तस्य उच्चारणकालः इत्यत्र इकारः अपि स्यात्, तस्यापि ह्रस्वः एकमात्रिकः उच्चारणकालः। तस्मात् अत्र सूत्रव्याख्यायां पूर्वसूत्रात् इदं यत् अणुदित् सवर्णस्य चा प्रत्ययः वर्तते इत्यतः अण् इति पदम् आनेयं भवति। एवञ्च स्वं रूपम् इत्यत्र यद् वर्तते स्वम् इत्यस्य आनयनम् आवश्यकं भवति। एवञ्च सवर्णस्य इति आवश्यकं भवेत्। तेन किं भवति? तपरः अण्, तपरः अण् इदं स्वस्य इति भवति। स्वस्य एवञ्च सवर्णस्य च, सवर्णस्य च संज्ञा। तपरः अण् स्वस्य सवर्णस्य च संज्ञा भवति। यथा अत्र इदं यत् स्थलमस्ति अयं तपरः अण् अस्ति, तपरः अण् अस्ति। अयं तपरः अण् अर्थात् अ इति वर्णः सम्प्रति, सः अण् स्वस्य अर्थात् ह्रस्वस्य अकारस्य एकस्य, एवञ्च तस्य ये सवर्णाः सन्ति, ये सवर्णाः वस्तुतः 18 सवर्णाः सन्ति, परन्तु सर्वे न ग्राह्याः। अधुना के ग्राह्याः इति चेत् तत्कालाः एव ग्राह्याः। अर्थात् अ इत्यस्य यावान् उच्चारणकालः तावान् उच्चारणकालः येषां स्वसवर्णानां तेषां संज्ञा। अ इत्यस्य 18 सवर्णाः, तेषु के ग्राह्याः इति चेत् अ इत्यस्य सवर्णेषु येषाम् उच्चारणकालः तपरः यः अकारः वर्तते तावान् उच्चारणकालः येषाम् अस्ति ते अत्र तेषाम् अयं संज्ञा भवति, ते संज्ञिनः भवन्ति। तस्मात् एकः अ, एकः ईदृशः अस्य ये षट् भेदाः सन्ति तेषां संज्ञा भवति। ये ते षड् भेदाः अत्र किञ्चित् तथा प्रदर्शनार्थम् आनीताः इति। एवं रूपेण अत्र स्वरितचिह्नं किमपि एकम् आवश्यकमस्ति। तत् चिह्नं कथं दातव्यं चेत् शिरोरेखा दातुं शक्यते वा? शिरोरेखा अत्र शिरसि रेखा, शिरोरेखा भवति वा? शिरसि रेखा, शिरोरेखा स्ट्रैक् थ्रू वर्तते, तेन न कार्यं भवति। किञ्चित् भेदप्रदर्शनार्थम् इदं परन्तु स्ट्रैक् थ्रू इत्यनेन तु अस्माकं लाभो न भवति। भवतु इति एवं रूपेण एते षड् भेदाः सन्ति। तर्हि एवं रूपेण एकः तपरः स्वसवर्णानां, तत्र अधुना यदि क्वचित् इत् अस्ति तर्हि किं बोद्धव्यम् इति चेत् अयम् इत् इत्यत्र तपरः वर्तते, अयम् इकारः तपरः वर्तते, तर्हि तस्य ये षड् भेदाः सन्ति ह्रस्वाः तेषाम् अयं संज्ञा भवति। दीर्घानां न भवति, प्लुतानां च न भवति। एवं रूपेण यदि क्वचित् आत् इति लिखितम्, आत्
तर्हि अत्र तपरकरणम् इति सामान्यतः वयं वक्तुं शक्नुमः। परन्तु अयम् आत् केवलं स्वस्य ये षट् भेदाः सन्ति, ये केऽपि तथा प्रदर्शनीयाः सन्ति, एते षड् भेदाः अत्र एवं रूपेण षट् अनुनासिका षट् अनुनासिकाः इति। एकः अयम् अनुदात्तः, अधोरेखा दर्शनीया, अधोरेखा दर्शनीया, अत्र च अथो एवं किमपि वैचित्र्यार्थमानि भवतु, एतेषां संज्ञा भवेत्। परन्तु किम् अयम् आत् ह्रस्वानामपि संज्ञा भवेत्? यदि अयम् आत् ह्रस्वानामपि संज्ञा भवेत्, तर्हि आचार्यः अ, तर्हि आचार्यः अत् इत्येव वदेत्। तेन अथवा केवलम् अ इत्येव वदेत्, तर्हि अनुदित सवर्णस्य च प्रत्यय इत्यनेन दीर्घानामपि ग्रहणं स्यात्। अत्र आत् इति लेखने अधिकः प्रयत्नः दृश्यते। अ इति वर्णं त्यक्त्वा आ इति वर्णस्य उच्चारणं कृतम्। अयं यः अधिकः प्रयत्नः वर्तते, तेन इदम् अवगम्यते यत् ह्रस्वानां ग्रहणं न अभिप्रेतम्। तस्मात् अत्र तपरस्तत्कालस्य इति संज्ञासूत्रं विनैव अयं केवलं दीर्घानामेव बोधकः भवेत्। कुतः दीर्घानामेव बोधकः भवेत्? प्रयत्नाधिक्यात्। अत्र आत् इति वचने अधिकः प्रयत्नः वर्तते, तेन ह्रस्वः न ग्राह्यः इति स्वतः सिद्ध्यति। तदर्थं तपरस्तत्कालस्य इति सूत्रस्य आवश्यकता न भवेत् इति एवं रूपेण अत्र बोद्धव्यमस्ति। तर्हि एवं तपरस्तत्कालस्य इति इदं सूत्रं समाप्तं भवति। तत्र उच्यताम्। उदात्त अनुदात्त सुदित च इति एतेषाम् उच्चारणकालः कः? ते अपि सवर्णाम् इति। क्षणम्। तत्र वस्तुतः ह्रस्वः दीर्घः प्लुतः ये प्लुतः इति एते ये वर्णाः भवन्ति, तेषां तेषामेव भेदाः भवन्ति। उदात्तः, अनुदात्तः, स्वरितः इति एते। उदात्तः एकः ह्रस्वः एव उदात्त। अत्र इदम् इति पुनः दर्शयामि। यथा एते सर्वेपि ह्रस्वाः सन्ति एवं, तो सर एकः ह्रस्वः एव अनुदात्तः भवति, एकः ह्रस्वः एव उदात्तः भवति, एकः ह्रस्वः एव स्वरितः भवति। स च पुनः अनुनासिकः भवति। अनुनासिकेषु अपि पुनः एकः अनुदात्तः, उदात्तः, स्वरितः इति भवति। तत्र का समस्या? हम्म। हम्म? हाँ। एवं दीर्घस्यापि एवमेव भवेत् यथा अत्र प्रदर्शितम्। इदं तु अ, तत्र यदा समाहारः, स्वरितः इत्यादीनि सूत्राणि आलोचितानि तदा इदम् उक्तमस्ति। सुदितस्यापि उच्चारणकालः एकमात्रिकः एव। स्वरितस्यापि उच्चारण स्वरितस्य स्वरितस्य त्रिविधः स्वरितः भवति। ह्रस्वः स्वरितः, दीर्घः स्वरितः, प्लुतः स्वरितः। एवम् अग्रिमं सूत्रं द्रष्टव्यमस्ति। तदिति चेत् तत्सूत्रम् अस्ति स्वं रूपं शब्दस्या शब्दसंज्ञा, परन्तु तदर्थं कालः आवश्यकः। स्वं रूपं शब्दस्या शब्दसंज्ञा।
जलं प्रदर्शयामि। सर्वप्रथमं पदच्छेदः स्वं रूपं शब्दस्य अशब्द संज्ञा। इदं सूत्रं लघुसिद्धान्तकौमुद्यां नास्ति। स्वं रूपं शब्दस्य अशब्द संज्ञा इति। स्वं इत्यस्य अर्थः अर्थः एव, अर्थः, वाच्यः अथवा अभिधेयः। यथा एकं पदं भवति, घट इति पदं भवति, एवञ्च जलाहरणपात्रं तस्य अर्थः भवति। तर्हि घटः इति पदं, जलाहरणपात्रं तस्य अर्थः, रामः इति पदं, दशरथपुत्रः तस्य अर्थः। तर्हि अत्र स्वम् इत्यनेन अर्थः गृह्यते। रूपम् इत्यनेन आनुपूर्वी ग्राह्यः। आनुपूर्वी इत्यस्य कः अर्थः? यथा रामात् इति पंचमेकवचनान्तं पदमस्ति। अत्र र इति वर्णात् परम् आ इति वर्णः, ततः परं म इति वर्णः, ततः परं पुनः आ वर्णः, ततः परं तकारः। तर्हि अत्र र आ म आ त इति एतेषां वर्णानां विशिष्टः क्रमः वर्तते, अथवा एते वर्णाः विशिष्टक्रमेण वर्तन्ते इति। एतेषां वर्णानां विशिष्टक्रमेण विद्यमानः समुदायः आनुपूर्वी इति उच्यते। एतेषां वर्णानां विशिष्टक्रमेण विद्यमानः अयं समुदायः एव आनुपूर्वी। तर्हि रामाद् इति एका आनुपूर्वी। यदि अत्र वर्णानां क्रमे भेदं कुर्मः तर्हि भिन्ना आनुपूर्वी भवेत्। तस्मात् अत्र इयम् आनुपूर्वी इति उच्यते। तर्हि रूपं, शब्दस्य रूपं किम् इति चेत् शब्दस्य रूपम् आनुपूर्वी, क्रमेण विद्यमानाः वर्णाः अथवा क्रमेण विद्यमानाः माणानां वर्णानाम् अयं समुदायः एव तस्य रूपं भवति। एवं तर्हि सामान्यतः अत्र किमिदम्, अत्र कः प्रसङ्गः, तदर्थम् इदमेकं सूत्रम् आलोच्यम्। अग्नेर् ढक् इति एकं सूत्रमस्ति पाणिनीयतन्त्रे। अत्र अस्य अर्थः अग्नि इत्यस्मात् परं ढक् योजनीयः। अग्नि इत्यस्मात् परं ढक् योजनीयः इति तर्हि सामान्यतः वयम् अग्नि इति पदेन अग्निपदार्थमेव जानीमः। अग्नि, अग्नेः परं, तर्हि अग्नि इति पदार्थम् आनीय ततः परं ढक् इति प्रत्ययः योजनीयः इति प्रथमतः एवम् अर्थः बुद्धौ स्फुरति। तर्हि किम् अग्निम् आनयामः, अर्थात् वह्निः यः वर्तते, येन अस्माकं पाकादिकार्यं भवति, ज्वलनं भवति, तादृशपदार्थम् एव आनीय ततः परं ढक् प्रत्ययः योजयितुं शक्यते वा? अग्निः पदार्थः वर्तते, ढक् प्रत्ययः शब्दः वर्तते, तर्हि अग्निपदार्थात् परं ढक् शब्दस्य योजनं कथं सम्भवति? नैव सम्भवेत्। एवञ्च यदि एवं तर्हि व्याकरणे यत्र यत्र एवम् अग्नि, वह्नि, जल इत्यादि शब्दाः सन्ति तत्र सर्वदैव जगति विद्यमानाः पदार्थाः आनेतव्याः, ततः परं प्रत्ययानां योगः कर्तव्यः। यथा वयं गृहे वर्णलेपं कुर्मः, तद्वदत्र पदार्थाः आनेतव्याः, तत्र शब्दलेपः कर्तव्यः। एवं तु न सम्भवति। तस्मात् अत्र किम् आयाति इति चेत् अग्नि इति पदेन अर्थः न ग्राह्यः। अर्थः न ग्राह्यः इति आनुपूर्वी किं तत् यदुक्तम् अर्थः, वाच्यः, अभिधेयः अयं न ग्राह्यः। किं तर्हि ग्राह्यम्? आनुपूर्वी ग्राह्या। आनुपूर्वी ग्राह्या तद्येन किं भवति? अग्नि इति आनुपूर्व्याः परं ढक् प्रत्ययः योजनीयः, तच्च सम्भवति। एवञ्च यदि एवं तर्हि व्याकरणे इदं स्वतः एव सिद्धं भवति, तत्र का विशेषता वर्तते? यतोहि अर्थात् परं तु प्रत्यययोगः अथवा अर्थे कार्यं न सम्भवति। व्याकरणे अर्थानां संस्कारः न भवति। यदि संस्कारः कर्तव्यः शब्दानां, पदानाम् एव संस्कारः कर्तव्यः भवति।
तर्हि अस्य सूत्रस्य का आवश्यकता? तर्हि तत्र उक्तं भवतु, अत्र शब्दानामेव संस्कारः भवति, अर्थानां न भवति, परन्तु अग्नेर्ढक् इत्यनेन कश्चित् एवमपि गृह्णीयात् यत् अग्नि, वह्नि, अनल, अनल, पावक इति एते पर्यायवाचकाः शब्दाः सन्ति, तेभ्योऽपि ढक् प्रत्यययोगः भवतु इति। तद्वारणाय उच्चारितः शब्दः, अत्र सूत्रे इदं सूत्रं वर्तते, सूत्रे यः शब्दः उच्चारितः वर्तते तस्मात् तस्य शब्दस्य या आनुपूर्वी, तस्मात् परमेव अनुपूर्व्याः परम एव कार्यं कर्तव्यं, न तु पर्यायवाचिभ्यः अपि शब्देभ्यः इति एकः अर्थः। एवञ्च उच्चारितः यः शब्दः वर्तते तस्य यः अर्थः अस्ति सः अर्थः अर्थात् परं न भवति, परन्तु अर्थविशिष्टात् शब्दात् कार्यं भवतु इति, अर्थविशिष्टात् शब्दात् कार्यं भवतु। व्यवहारे अग्निम आनय, अग्निम ज्वालय, तर्हि अर्थेन कार्यं भवति, न तु शब्देन। न कोऽपि शब्दं ज्वालयति, न कोऽपि शब्दम् आनयति, किं तर्हि करोति? अग्निमेव आनयति, अग्निमेव ज्वालयति। तर्हि तत्र व्यवहारे अर्थः प्रधानो भवति, व्याकरणे अर्थः गौणो भवति। व्याकरणे आनुपूर्वी अर्थात अर्थविशिष्टः शब्दः अर्थ अथवा अर्थविशिष्टा आनुपूर्वी एव व्याकरणशास्त्रे प्राधान्यं भजते। तस्मादत्र व्याकरणशास्त्रे अर्थस्य गौणता वर्तते, एवञ्च आनुपूर्व्याः महत्त्वं वर्तते, वैशिष्ट्यं वर्तते। तर्हि अत्र किम् आयातम् इति चेत् पर्यायवाचिभ्यः कार्यं न कर्तव्यं, सूत्रे गृहीतं यत् पदमस्ति, यः शब्दः गृहीतः वर्तते तस्य या आनुपूर्वी, तस्मात् परमेव कार्यं कर्तव्यम्। एवञ्च अर्थात् परं कार्यं नैव सम्भवति, तस्मात् वारणस्य तथा आवश्यकता नास्ति, अर्थविशिष्टात् शब्दात् कार्यं भवतु। तर्हि अग्नि इति आनुपूर्व्याः परमेव ढक् प्रत्ययः योज्यते, न तु वह्नि इति शब्दात् परं, न तु न वा अनल इति शब्दात् परम् इति एवम् अत्र अर्थः बोद्धव्यः। परन्तु अत्र सूत्रे अशब्दसंज्ञा इत्यपि एकं पदम् आयाति। अशब्दसंज्ञा किमिदम् अशब्दसंज्ञा? तर्हि अस्य एवम् अर्थः कर्तव्यः भवति, शब्दशास्त्रे या संज्ञा तां विना अथवा तां विहाय इति। शब्दे शब्दे संज्ञा, अत्र समासः द्रष्टव्यः चेत् शब्दे संज्ञा शब्दसंज्ञा, परंतु शब्द इत्यस्य क्या अर्थः? तर्हि शब्दशास्त्रे इति अर्थः क्रियते, शब्दशास्त्रे या संज्ञा इति अर्थः कर्तव्यः भवति। तर्हि शब्दशास्त्रे या संज्ञा सा शब्दसंज्ञा, एवञ्च न शब्दसंज्ञा अशब्दसंज्ञा, अर्थात् शब्दशास्त्रे या संज्ञा कृता अस्ति तां संज्ञां विहाय अन्यत्र इदं कार्यं कर्तव्यं। यथा कर्मणि द्वितीया इति एकं सूत्रमस्ति, कर्मणि द्वितीया। तर्हि कर्मणि द्वितीया इत्यत्र कर्म इति शब्दशास्त्रीया संज्ञा वर्तते। तत्र तदर्थं कर्तुरीप्सिततमं कर्म इति एकं सूत्रमस्ति, तेन शब्दशास्त्रे इयं संज्ञा कृता अस्ति। कर्म किम् इति शब्दशास्त्रे एव उक्तं, कर्तुरीप्सिततमं कर्म इति इयं संज्ञा शब्दशास्त्रीया संज्ञा, शास्त्रे कृता संज्ञा। यदि अत्र कर्मणि द्वितीया इत्यत्र प्रकृतसूत्रं यद्वर्तते, स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्य प्रवृत्तिं स्वीकुर्मः, तर्हि किम आयाति इति चेत् कर्म इति या आनुपूर्वी वर्तते ततः परं द्वितीया योजनीया इति एव। कर्मणि द्वितीया इत्यस्य अर्थः, कर्मणि इत्यत्र यत् या मूला आनुपूर्वी वर्तते का सा इति चेत् कर्मन् इति, कर्मन् इति मूलशब्दः वर्तते। तर्हि इयं या आनुपूर्वी वर्तते तस्याः परम् एव द्वितीया योजनीया, तेन कर्म इति पदनिष्पत्तिः भवेत्। साधु, समस्या नास्ति, कर्म इति पदनिष्पत्तिः न निष्पत्त्या न कापि क्षतिः, परन्तु इदं न अभीष्टम्। किमत्र अभीष्टं वर्तते?
शब्दशास्त्रे यस्य यस्य कर्मसंज्ञा भवति तस्मात् परं द्वितीया प्रयोक्तव्या। यदि मंत्र इति शब्दः वर्तते, तस् मंत्रः यदि कर्मत्वेन गृह्यते, अनुक्तं कर्म भवति चेत् तत्र द्वितीया प्रयोक्तव्या एवम् अपेक्षितमस्ति। तर्हि कर्मणि द्वितीया इत्यनेन किं ग्राह्यं? शब्दशास्त्रे इयं संज्ञा वर्तते, तर्हि शब्दशास्त्रे अस्य सूत्रस्य प्रवृत्तिर्मास्तु। स्वं रूपं शब्दस्य इति अस्य अंशस्य प्रवृत्तिर्मास्तु, तद्वारणाय एव अत्र अशब्दसंज्ञा इति उक्तं। तेन किं भवति? अत्र कर्मणि इत्यत्र कर्मन् इति आनुपूर्वी न गृह्यते, परन्तु कर्म यस्य यस्य संज्ञा भवति तादृशं कर्म गृहीत्वा तस्मात् परं द्वितीया प्रयोक्तव्या भवति। एवं रूपेण अथवा वृद्धिपदं यत्र यत्र आयाति तर्हि अत्र वृद्धिः कर्तव्या। तर्हि किं कश्चित् अत्र अनेन सूत्रेण किं भवेत्? वृद्धि इति या आनुपूर्वी वर्तते सा तत्र योजनीया भवेत्। यथा अत्र अनु एकं एकं स्थलं स्वीकुर्मः। अ तस्मात् परम् ए आयाति चेत् वृद्धिः भवति ऐ इति, परन्तु ए ऐ इति अनयो इति अत्र द्वयोः एवं सामीप्यं भवति, सन्धिर्भवति चेत् तत्र वृद्धिः कर्तव्या। तर्हि किं कर्तव्यम्? एवं कर्तव्यं वा? वृद्धिः इति पदस्य यदि आनुपूर्वी एव गृह्यते तर्हि द्वयोः मेलनेन वृद्धि इति आनुपूर्वी कर्तव्य इति अर्थः आयाति, परन्तु तन्न। किं तर्हि कर्तव्यं? वृद्धि शब्दस्य यः अर्थः वर्तते, कः सः? ऐ औ आ ऐ औ इति अर्थः वर्तते, तेषु अन्यतमः योग्यश्च अत्र कर्तव्यः, तेन ऐ इति अत्र क्रियते। तर्हि वृद्धि इति व्याकरणशास्त्रीया संज्ञा वर्तते। तत्र वृद्धिपदं यदा उच्चार्यते तदा पदानुपूर्वी या वर्तते तस्याः ग्रहणम् अकृत्वा तत्संगिनः एषा संज्ञा वर्तते तत्संगिनः एव गृह्यन्ते इत्यत्र अशब्दसंज्ञा इत्यस्य भावः वर्तते इति एतावता अलम्। स्वं रूपं शब्दस्या शब्दसंज्ञा एवम् अलम्।